गुरये नमः। महर्ष्यपतिं देवं महर्ष्यमथो भुवं नमो मद्धं गुरुतमं नमो गुरुपरम्परां स्वस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशं इष्टदं वन्दे परिवारचक्रवर्तिनम्। आदरणीय अध्यक्ष महोदयः, वन्दनीय गुरुपादाः, श्रद्धेयाः आध्यात्म बंधु भ्रातृ भगिन्यः, मम नाम लक्ष्मीनारायण रावः। अस्माकं गृहे आयोजिते विश्वज्ञ मोदिनी समारम्भे समुपस्थितानां सर्वेषां आदरणीय स्वागतं प्रणामं च। अहम् अद्य श्रीमद्वाल्मीकि रामायणे बालकाण्डे प्रथमसर्गे अर्थात् संक्षेपरामायणे अष्टसप्ततितमश्लोकस्य अनुवादं यथाशक्ति करोमि। श्लोकस्य अनुवादं यथाशक्ति करोमि। अन्ते संक्षेपेण सुन्दरकाण्डस्य निरूपणं तात्पर्यं वदामि, निरूप्य तात्पर्यं वदामि। अतः श्लोकः: सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं निवेदयदमेयात्मा द्रष्टासीतेति तत्त्वतः। पदच्छेदः: सः अभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं निवेदयत् अमेयात्मा द्रष्टा सीता इति तत्त्वतः। अतः अन्वयः: अमेयात्मा सः हनुमान् महात्मानं रामम् अभिगम्य प्रदक्षिणं कृत्वा सीता द्रष्टा इति तत्त्वतः निवेदयत्। अहं शब्दरूपाणि तथा व्याकरणविशेषान् वदामि। सः दकारान्त तद् शब्दस्य प्रथमपुरुष एकवचनं, पुल्लिङ्ग प्रथमपुरुष एकवचनं। अभिगम्य, अभि उपसर्गपूर्वक गम्लुगतौ धातोः प्रथमपुरुष गम्लुगतौ अभिगम्य लेप् प्रत्ययान्त अव्ययं। सोऽभिगम्य, सः अभिगम्य, सः प्लस् अभिगम्य, सः अभिगम्ययोः मध्ये अल्चिन् समेत ओकारादेशः अत्र भवति। ते विशेष विसर्गसन्धिनियमानुसारेण अल्चिन्न समेत ओकारादेशः। महात्मानं नकारान्त पुल्लिङ्ग महात्मन् शब्दस्य द्वितीय विभक्ति एकवचनं। महाञ्चासौ आत्मा च महात्मा तं महात्मानम्, अथवा महात्मा आत्मा यस्य सः महात्मा, महान् आत्मा यस्य सः महात्मा तं महात्मानं कृत्वा, दृकृङ्करणे धातोः ता प्रत्ययान्त अव्ययं शब्दः, ता प्रत्ययान्त शब्दः महात्मानं कृत्वा अव्ययं प्रत्ययान्त अव्ययं। रामम् अकारान्त पुल्लिङ्ग द्वितीय विभक्ति एकवचनं। रामं प्रदक्षिणम् अकारान्त नपुंसकलिङ्ग द्वितीय विभक्ति एकवचनं। दक्षिणवर्तेन देवादिकान् उद्दिश्य भ्रमणं प्रदक्षिणम् अर्थः, अथवा प्रगतं दक्षिणामिति प्रदक्षिणं।
न्यवेदयत् नी उपसर्गपूर्वक वद व्यक्तायां वाचि धातोः लङ्गि प्रथमपुरुष एकवचनं करेक्ट् अल्ल निवेदयात्मा निवेदयत् अमेयात्मा निवेदयात्मा जस्व सन्धिः अत्र अस्ति निवेदयत् नी प्लस् अवेदयत् निवेदयत् अत्र इंटर्नल अंतर्गत यन् सन्धिः अस्ति निवेदयत् अमेयात्मा नकारान्त पुल्लिंग प्रथम विभक्ति एकवचनम् अत्र न मेयः अमेयः अमेयः आत्मा यस्य सः अमेयात्मा बहुव्रीहि समासः अस्ति अत्र द्रष्टा अत्र दृशिर् प्रेक्षणे धातोः द्रष्टा ता प्रत्ययान्त अव्ययम् सॉरी तृत् प्रत्ययान्त शब्दः द्रष्टृ इति द्रष्टृ ऋकारान्त शब्दः द्रष्टृ शब्दः ऋकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनं द्रष्ट्रा द्रष्टा ओके एकवचनं प्रथमा विभक्ति एकवचनं सीता आकारान्त स्त्रीलिंग प्रथमा विभक्ति एकवचनम् इति अव्ययं सीतेति सीता इति सीतेति गुणसन्धिः अत्र गुणसन्धिः अस्ति तत्त्वतः अव्ययम् इति अव्ययं तत्त्वतः अव्ययं तात्पर्यं देवर्षिणा नारदेन महर्षि वाल्मीकि महर्षिम् उद्दिश्य कथितः संक्षिप्त रामायणस्य सुन्दरकाण्डस्य निरूपणः अत्र अस्ति निरूपणस्य अन्तिमश्लोकः निरूपणम् अत्र अस्ति द्विसप्ततितमश्लोकम् श्लोकात् आरभ्य एतत् श्लोकपर्यन्तम् अर्थात् अष्टसप्ततितमश्लोकपर्यन्तं सुन्दरकाण्डस्य निरूपणः प्रस्तुतं सप्तश्लोकेन सुन्दरकाण्डस्य निरूपणं प्रस्तुतः सप्त इति संख्याः रामस्य प्रियसंख्याः इति ज्ञानिनः वदन्ति रामः सप्तमे नक्षत्रे जातः पुनर्वसु नक्षत्रे जातः रामायणं च सप्तकाण्डात्मकम् अस्ति रामायणस्य सप्तकाण्डात्मकम् अस्ति आचार्यमध्वस्य महाभारततात्पर्ये अपि सप्तमे अध्याये रामभक्तस्य हनुमतः महत्कार्य कार्यस्य वर्णनम् अथवा सुन्दरकाण्डस्य वर्णनम् अस्ति राघवेन्द्रयतिविरचि कृतः भावसंग्रहे अपि सप्तमश्लोकः सुन्दरकाण्डस्य भावः निरूपितः सप्तमश्लोके भावः निरूपितः एतत् श्लोकम् एवम् अस्ति यस्य श्रीमान् अनुग्रहात् यस्य श्रीमान् तप्पितु नंबर कण्डु यस्य श्रीमान् अनुग्रहात् ಹೇಳ್ತೇನೆ यस्य श्री हनुमात् अनुग्रहात् तीर्णाम्बुधिः लीलया लंकां प्राप्य निशाम्य रामदयितां भग्त्वा वनां राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तापुनः तीर्णाब्धिः कपिभिर्युतो यमनवत् तं रामचन्द्रं भजे श्लोकस्य अन्वयः एवमस्ति यस्य अनुग्रहात् श्री हनुमान् लीलया अम्बुधिं तीर्णः लंकां प्राप्य रामदयिताम् अर्थात सीतां निशाम्य रामदयितां सीतां निशाम्य वनं भङ्क्त्वा अक्षादीन् राक्षसान् हत्वा विनिहत्य मीन्स् हत्वा दशकं वीक्ष्य रावणं वीक्ष्य तां पुरीम् अर्थात् लङ्कां दग्ध्वा पुनः अब्धिं तीर्णः कपिभिः युतः यम् अनयत् तं रामचन्द्रं भजे हनुमान् सम्पातेः जाम्बवतश्च प्रेरणया श्रीरामं स्मरन्
महेन्द्रपर्वतात् शतयोजन विस्तीर्णं सागरं तीर्त्वा सागरं कृतवान्। मार्गे शिवशाला शिवशालं मैनाकं नागमातं सुरसां नागमातरं सुरसां राक्षसीं सिमिकां च विवेकधैर्याभ्याम् अतिक्रम्य समुद्रं तीर्त्वा रावणपालितां लङ्कां प्राप्य अथवा दृष्ट्वा सूक्ष्मरूपेण सीताम् अन्वेष्टुम् आरब्धवान्। अन्ते अशोकवनिकायां राममेव स्मरन्तीं पतिव्रतां सीतां धर्मनिष्ठां सीतां ददर्श। सः रामप्रेषितम् अङ्गुलीयकम् अभिज्ञानं सीतायै दत्त्वा रामकथां कथयित्वा रामस्य शीघ्रागमनविषये शीघ्रागमनविषये रामस्य शीघ्रागमनविषये तस्याः दृढं विश्वासं जनितवान्। तस्याः दृढं विश्वासं सीतायाः दृढं विश्वासं जनितवान्। ततः लङ्कायां स्थितं तोरणं नशित्वा अक्षां सहितं बहून् राक्षसान् हत्वा स्वसामर्थ्येन विधिबलेन च जेतुं शक्तः अपि रामकार्यं स्मरन् सः स्वेच्छया बन्धितः अभवत्। ततः रावणं दृष्ट्वा सीतां विना लङ्कां दग्ध्वा शीघ्रं सागरं लङ्घयित्वा वीरवानरैः सह समेतः किष्किन्धां प्राप्तवान्। तत्र हनुमान् सर्वैः कपिवीरैः सह सुरेश्वरम् अगणितगुणाभिरामं श्रीरामं भक्त्या प्रणामं कृतवान्। यथार्थतया अहं सीतां दृष्टवान्, सम्भाषणं कृतवान्, अभिज्ञानम् अङ्गुलीयकं दत्त्वा चूडामणिं गृहीतवान् इत्यादि वचनेन सः सर्वपूर्ववृत्तान्तम् अवेदयत्। सीता दत्तं चूडामणिं तस्य रामस्य चरणयोः समर्पितवान्। सः कदापि असत्यं न अवदत्। एतेन हनुमतः भक्तिः सत्यनिष्ठा च प्रकटिता। अत्र हनुमान् अमेयात्मा इति वर्णितः। एतावानिति मातुं ज्ञातुम् अशक्यम् आत्मस्वरूपं यस्य सः अन्मेयात्मा इति श्री विद्यामान्यतीर्थेन निरूपितः। विष्णुसहस्रनामोक्तम् अमेयात्मा नाम भगवतः अनन्तरं हनुमति अर्थात् प्राणे प्रसिद्धम्। अत्यन्तभक्तिभरितस्य हनुमतः महस्सेवं प्रति अन्यं किमपि दातुं न योग्यम् इति मन्यमानः बहु सन्तुष्टः परमसन्तुष्टः श्रीरामः अधिकं स्वात्मप्रदानं कुर्वन् हनुमन्तं दृढम् आलिङ्गितवान्। अहो हनुमतः भाग्यं मम बहु अहम् एक्चुअली संस्कृते बालकः अस्मि किञ्चित् न जानामि यतः शक्ति निवेदनं कृतवान्। आचार्यस्य उपकारं सर्वदा स्मरामि। धन्यवादः।